Oh,
Mahal.
निश्चलो निरंजनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ॐ इत्यग्रे व्याहरे नम इति पश्चात् नारायणायेत्युपदिष्टा अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमधेति अनवब्रुवत् सर्वमायुरेति विन्दते प्राजापत्यगुं रायस्पोषं द्वौपद्यं ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति काले कथा समभरत्तले ततो मिति यमुक्त्वामुच्यते योगी जन्म संसारबन्धनात् ॐ नमो वैकुण्ठभुवनलोकङ्गमिष्यति त्रविदं परं पुण्डरीकं विज्ञानधनं तस्मात् तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्म एतदथर्वशिरो यो धीते प्रातरति यानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माध्यं दिनमादित्याभिमुखो धीयानं पञ्चपादकोपपादका आश्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषद सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै Bye.
Shanti, shanti, shanti.